Vivaha Mantraha. For a happy and prosperous married life, good relationship and rapport between married couples, to be blessed with good and intelligent children, and to ensure a happy and united family, Vivaha Mantraha are recited. Atha Vivaha Mantraha Om Satyenotta Bhita Bhumesuryenotta Bhita Dyauh ऋतेनादित्यास्तिष्ठन्ति दिविसोमो अधिश्रितः सोमेनादित्या बलिनः सोमेन पृथिवीमहि अथो नक्षत्राणामेषामुपस्थे सोम आहीदः सोमम् मन्यते पपिवान् यत्सम् पिंशन्त्योषधिम् सोमम् यम् ब्रह्माणो विदुर्लतस्याश्नाधिगश्चन आच्छद्विधानैर्गुपितो भार्गतैः सोमरक्षितः ग्राम्रामिच्छृण्वन् तिष्ठति न ते अश्नादिपार्थिवः यत्त्वा देव प्रपिबन्ति तत आप्यायते पुनः वायुः सोमस्य रक्षिता समानाम् मासाकृतिः रैभ्यासीदनुतेजीनाराशंसेन्योचने सूर्याया भद्रमिद्वा सोगाधजैति परिष्कृतम् चित्तीराबुपपर्हणम् चक्षुरा अभ्यञ्जनम् द्यौर्भौमेः कोज आसीत्यरयात् सूर्यापतिम् स्तोमा आसन्मृदितयः कुरीरम् छन्दवोपशः सूर्याया अश्विना वराग्निरासीत् पुरोगवः सोमो वधूजुरभवदश्विनास्तामुभावरा सूर्यां यत्पत्येशं सन्तीं मनसा सविता ददात् मनो अस्या अन आसीद्यौरासेदुदच्छति शुक्रवनद्वाहा वास्तां यरयात् सूर्यागृहम् ऋत्सावाभ्याभिहीतौ गावौ ते सामनावीदः श्रोत्रम् ते चक्रे आस्ताम् दिविपन्थाश्चराधरः शुची ते चक्रे याद्या व्यानो अक्ष आगतः अनो मनस्मयम् सूर्यारोहत्प्रयति पतिम् सूर्याया महतुः प्रागात् सवितायमवातृजते अघासु हन्यन्ते गावोऽर्जुन्योः पर्युह्यते यदश्विना पृच्छमानावयातम् त्रिचक्रेण वहतुम् सूर्यायाः विश्वे देवा अनुतद्वामजानन् पुत्रः पितरावृणीतपूषा यदजातम् शुभस्वदेवरेयम् सूर्यामुप क्वैकम् चक्रम् वामासीत् क्व देष्ट्रायतस्थतुः द्वे ते चक्रे सूर्ये ब्रह्माणैरुदुधा वेदुः अथैकम् चक्रम् यद्गुहा तदद्धातय यद्वेदुः सूर्याये देवेभ्यो मित्राय वरुणाय च ये भूतस्य प्रचेरद इदम् मेभ्यो करम् नमः पूर्वपरम् शरदो माजयैतो शिशु क्रीडन्तौ परेजादो अध्वरम् विश्वान्यन्यो भुवनाभितश्च ऋतु रञ्जो विदधज्जायते पुनः नवो नवो भवति जायमानोऽह्नाम् केतुरुजगा मेत्यग्रम् भागम् देवेभ्योऽपि दधात्याजन्द्रचन्द्रमास्तिरते दीर्घायुः सुखिम् शुकम् शल्मलिम् विश्वरूपम् हिरण्यवर्णम् सुवृतम् सुचक्रम् आरोगसूर्ये अमृतस्य लोकम् स्योदम्बत्येव गतुम् कृणुष्व उदीर्ष्वातः पदेवतीह्ये ये येषा विश्वावसुम् नवसा गीर्भिरेळे अन्यामिच्छपि दृशदम् व्यक्ताम् सते भागो जनुषा तस्य विद्धि उदीर्ष्वातो विश्वावसो नवसेणामहे त्वा
안야미차 프라파르야 암삼 자얌 파티아 스르제 안르크샤라 르자바산 두반타예 베사카 요얀디노 바레잠 사바르야마삼 바고 노니니얏 삼자스 파티암 수자바마스투 데바 प्रत्मामुञ्च विवरुणस्यपाशाद्ये नत्वा बध्नात् सविता सुजेवाः ऋतस्य योनौ सुकृतस्य लोके रिष्टाम् त्वा सहपत्या दधामि प्रेतो मुञ्चामिदामुतः सुबद्धाममुतस्करम् यथेयमिन्द्रमीढ्वः सुपुत्रा सुभगासयति पूषा त्वेतो न यतो हस्तगृह्याश्विना त्वा प्रवहताम् रथेन गृहान् गच्छ गृहपत्नी यथा सो वशिनी त्वम् विदधमावदासि इह प्रियम् प्रजया ते समृद्ध्यतामस्मिन् गृहे गार्गपत्याय जागृहि येनापत्या तन्वा अंसं सृजस्वाधाजिव्री विदधमावदाधः नीललोहितं भवति कृत्या शक्तिर्व्यज्यते ये धन्ते अस्या ज्ञातयः पतिर्बन्धेषु बध्यते परा देहिषा मूल्यं ब्रह्मभ्यो विभजावसु कृत्यैषा पद्मती भूत्व्या जायापीशते पतिम् अश्रीरातरुर्भवति रुचते पापया मुया पतिर्यद्वद्धो वो वो वाससा स्वमङ्गमभिदित्सदे ये वध्वश्चन्द्रं वहतुं यक्ष्मायन्ति जनादनु पुनस्तां यज्ञिया देवा नयन्तु यत आगताः मावीदन् परिपन्थिनो य आसीदन्ति दम्पती सुगेभिर्दुर्गमते तापभद्रान्त्वरादयः सुमङ्गलीरियं वधूरिमां समेत पश्यद सौभाग्यमस्यै दत्त्वा याथास्तं विवरेतन दृष्टमेतत्कटुकमेतद पाष्ठवद्विषमं नै ददत्तवे सूर्यां यो ब्रह्मा विद्यात् स इद्वाधूयमर्हति आशसनं विजसनमथो अधिभिकर्तनम् सूर्यायाः पश्य रूपाणि तानि ब्रह्मा तु शुण्ढते गृभ्णामि ते सौभगत्वा यहस्तं मया पत्या जलदष्टिर्यथासाः भगो अर्यमास पिता पुरन्धिर्मह्यं त्वा दुर्गार्गपत्याय देवाः तां पूषं क्षिवत मामेरजस्वजस्यां बीजं मनुष्या आवपन्दे यान ऊरूषति विश्रया तेजस्यामुषं नः प्रकरामशेपम् तुभ्यमग्रे पर्यवहन् सूर्यां वहतुनासः पुनः पतिभ्यो जायां दाग्ने प्रजया सह पुनः पत्नीमग्निरदादायुजा सह वर्चद दीर्घायुरस्यायः पतिर्जीवादिशरदः शतम् सोमः प्रथमो विविदे गन्धर्वो विविदपुत्तरः तृतीयो अग्निष्टे पतिस्तुरीयत्ते मनुष्यजाः सोमो ददद्गन्धर्वाय गन्धर्वो ददग्नये रयिं च पुत्रांश्चादग्निर्मह्यमथो इमाम् इहैव स्तं मा वियोष्टं विश्ववायुर्व्यश्नुतम् क्रीडन्तौ पुत्रैर्नतृभिर्मोदमानौ स्वे गृहे आनः प्रजां जनयतु प्रजापदिराजरसाय समनक्वर्य वा अधुर्मङ्गलीः पतिलोकमापेशन्नो भवद्विपदेशं ददृष्पदे अघोरचक्षुरपतिघ्नेधि शिवा पशुभ्यः सुमनाः सुमर्चाः वीरसूर्देवकामास्योदासन्नो भवद्विपदेशं ददृष्पदे इमां त्वमिन्द्रमीढ्वः सुपुत्रां सुभगां कृणु
दशास्याम् पुत्राराधे हि पतिमेकादशम् कृधि सम्राज्ञेष्वशूरे भव सम्राज्ञेष्वश्रुवाम् भव ननान्धरि सम्राज्ञे भव सम्राज्ञी अधिदेवृषु समञ्जन्तु विश्वे देवाः समापो हृदयजानिनौ सम्मातरिश्वासम् धाता समुदेष्ट्री दधातुनौ अविधवा भववर्षाणि शतम् साग्रम् तु सुव्रता तेजस्वी दयजस्वी दधर्मपत्नी पतिव्रता जनयद्बहुपुत्राणि मा च दुःखम् लभेत् क्वचित् भर्ता ते सोमपानित्यम् भवेद्धर्मपरायणः अष्टपुत्रा भवत्वम् च सुभगा च पतिव्रता भर्तुश्चैव पितृभ्रातुर्हृदयानन्दिनी सदा इन्द्रस्य तु यथेन्द्राणि श्रीधरस्य यथा श्रीया शङ्करस्य यथा गौरी तद्भर्तुरपि भर्तरि अत्रेर्यथा रुजूया स्याद्वसिष्ठस्याप्यरुन्धति कौशिकस्य यथा सती तथा त्वमपि भर्तरि ध्रुवैधिपो श्यामहि मह्यम् त्वादात् बृहस्पतेः मया पत्या प्रजावती सञ्जीव शरदशतम् ॐ